श्रीगुरुभ्यो नमः। अथ रघुवंशे द्वितीयसर्गे त्रयोविंशतितमं पद्यम्। गुरोस्सदारस्य निपीड्यपादौ समाप्य सान्ध्यं च विधिं दिलीपः दोहावसाने पुनरेव दोग्ध्रीं भेजे भुजोच्छिन्नरिपुर्निषण्णाम्। पदच्छेदः। गुरोः सदारस्य निपीड्य पादौ समाप्य सान्ध्यं च विधिं दिलीपः दोहावसाने पुनः एव दोग्ध्रीं भेजे भुजोच्छिन्नरिपुः निषण्णाम्। अधुना कथयति तदुत्तरम् इदानीं पूर्वस्मिन् पद्ये तावत् प्रसादचिह्नानि पुरःफलानि यत् सुदक्षिणा नन्दिनीं पूजयामास सा नन्दिनी पूजां प्रत्यग्रहीत् सामोदं प्रत्यग्रहीत् इति प्रागुक्तं। तदुत्तरं तया नन्दिन्या तावत् गोष्ठं प्रति गन्तव्यं, तत्र वत्सं प्रति दुग्धं देयम्। एवञ्च तावता कालेन अयं किं कृतवान्, दिलीपः किं कृतवान्? भुजोच्छिन्नरिपुः सः, भुजाभ्याम् उच्छिन्नाः रिपवः येन स्वीयाभ्यां भुजाभ्यां रिपवः उच्छिन्नाः, रिपवः शत्रवः, रिपुः शत्रुः, रिपवः शत्रवः उच्छिन्नाः निर्मूलिताः। एवञ्च येन स्वाभ्यां भुजाभ्यां शत्रवः सर्वेपि उन्मूलिताः, उच्छिन्नाः, विदारिताः, तथा भूतः दिलीपः तां दोग्ध्रीं पुनरेव भेजे, पुनः सेवितवान् तां दोग्ध्रीं, तां नन्दिनीं सेवितवान्। अत्र पुनरपि तन्नाम तथा तथा बलवान्, तथा सार्वभौमः सन्नपि सः धेन्वाः सेवां कृतवान् इति तदीयं वैशिष्ट्यं पुनरपि अत्र भुजोच्छिन्नरिपुः इत्यनेन अभिव्यक्तं भवति। एवञ्च भुजोच्छिन्नरिपुः सः दिलीपः सदारस्य गुरोः, सदारः दारैः सह वर्तते इति सदारः। दारशब्दः पुंसि बहुवचने भवति, पुल्लिङ्गे बहुवचने सर्वदा प्रयोक्तव्यः, पत्नीत्यर्थकः, पत्न्यर्थकः अयं शब्दः। एवञ्च दारैः सह वर्तते इति सदारः पत्न्या सहितस्य गुरोः वसिष्ठस्य पादौ निपीड्य चरणौ अभिवन्द्य सदारस्य गुरोः सपत्नीकस्य वसिष्ठस्य अरुन्धती सहितस्य वसिष्ठस्य पादौ निपीड्य चरणौ अभिवन्द्य। इदं निपीडनम् इति शब्दः ग्रहणम् इत्यर्थेपि प्रयुज्यते। यथा पाणिपीडन विधेरनन्तरम् इति कालिदासः कुमारसम्भवेपि प्रयुङ्क्ते। पाणिपीडनं नाम पाणिग्रहणम् इत्यर्थः। विवाहे तत् पाणिग्रहणम् इति कश्चन विधिर्वर्तते खलु, अतः पाणिग्रहणसंस्कारः इत्यपि क्वचित् प्रयुज्यते। एवञ्च ग्रहणार्थे पीडनम् इति शब्दोऽपि प्रयुज्यते। नो चेत् अत्र पादौ निपीड्य इत्यस्य तावत् पुनः वसिष्ठस्य कथं पीडनम् अनेन दिलीपेन क्रियते इति भावः उत्पद्येत। अत्र पीडनं निपीडनं नाम ग्रहणम् इत्यर्थः। पादयोः ग्रहणं नाम चरणयोः अभिवन्दनम्। एवञ्च पादौ निपीड्य चरणौ अभिवन्द्य सान्ध्यं विधिं समाप्य च, अत्र निपीड्य समाप्य इति द्वौ ल्यबन्तौ विद्येते। किं निपीड्य? सदारस्य गुरोः पादौ निपीड्य किं समाप्य? सान्ध्यं विधिं समाप्य। सान्ध्यं सन्ध्यायां कर्तव्यं, सन्ध्यायाः इदं सन्ध्यासम्बन्धि, सन्ध्याकाले यत् कर्तव्यं, यद्वा सन्ध्याकाले यः कर्तव्यः तथा भूतः विधिः सान्ध्यः विधिः अण्प्रत्ययः। एवञ्च सान्ध्यं विधिं सन्ध्याकाले कर्तव्यम् अनुष्ठानं समाप्य निर्वर्त्य च, समाप्य च सान्ध्यं च इत्यस्ति खलु, सान्ध्यं विधिं समाप्य च सन्ध्याकाले कर्तव्यम् अनुष्ठानं निर्वर्त्य च, निर्वर्तनं नाम करणम् इत्येव, कृत्वा च इत्यपि वक्तुं शक्यते। समाप्य सम्पाद्य इत्यपि वक्तुं शक्यते। सम्पाद्य निर्वर्त्य इत्यपि कोऽपि शब्दः ग्रहीतुं शक्यः। एवञ्च समाप्य निर्वर्त्य च दोहावसाने, दोहनस्य समाप्तौ तावता तत्र गोष्ठे तावत् गोदोहनं कृतं, सायङ्काले कर्तव्यं गोदोहनं तत् कृतं भवति
तत्सम्बन्धिभिर्जनैः एवञ्च दोहस्य अवसाने दोहनस्य गोदोहनस्य समाप्तौ दोग्ध्रीं दोहनशीलां दोग्ध्री दोग्धि तच्छीला इति दोग्ध्री एवं खलु तृन् प्रत्ययः एवञ्च दोग्ध्री नाम दोहनशीला दोहनशीलां तां धेनुं पुनः भेजे तामेव पुनः भेजे तामेव पुनः सेवितवान् तन्नाम तन्मध्ये नित्यानि यानि कर्तव्यानि नित्यकर्माणि इति कथ्यन्ते तेषाम् अनिवार्यतया करणं वर्तते अतः तदर्थं यावान् कालः तावन्तमेव कालं व्ययीकृत्य अवशिष्टः यः कोऽपि कालः भवतु स सर्वोऽपि गोसेवनार्थमेव अन्यत् किमपि स्वं कर्म किमपि तेन न क्रियते इति सोऽप्यंशः अभिव्यक्तः भवति तां धेनुम् एव पुनः भेजे एवञ्च सायङ्कालेऽपि तदुत्तरमपि सन्ध्याकर्मणः अनन्तरमपि गोसेवनमेव कृतम् एतत् किं मम डे ड्यूटी मम समाप्तं रात्रौ तावत् इदानीं विश्रान्तिं करिष्यामि इति नास्ति सायङ्कालेऽपि पुनः गोसेवनमेव अनुवर्तते इति कालिदासः कथयति पुनः अन्वयानुसारमर्थः वीक्ष्यताम् भुजोच्छिन्नरिपुः सः येन शत्रवः स्वभुजाभ्यां निर्मूलिताः तथा भूतः दिलीपः सः राजा सदारस्य गुरोः पादौ निपीड्य पत्नी सहितस्य गुरोः वसिष्ठस्य पादौ निपीड्य वन्द्य सान्ध्यं विधिं समाप्य च सन्ध्याकाले कर्तव्यम् अनुष्ठानं सम्पाद्य च अथवा निर्वर्त्य च दोहावसाने दोहनस्य समाप्तौ दोग्ध्रीं दोहनशीलां तां धेनुम् एव तां दोग्ध्रीम् एव दोहनशीलां तां धेनुम् एव पुनः भेजे पुनः सेवितवान् भजति भजते भजसेवायाम् इति धातुः उभयपदी भजते इति आत्मनेपदी पदित्वेन यदा गृह्यते सः धातुः तदा लिट्लकारे भेजे भेजाते भेजिरे इति रूपाणि भवन्ति अत्र भेजे सेवितवान् इति प्रागपि उक्तं खलु किं तस्य तत्र अयं काव्यं सदुपदेशार्थं भवति इति कथ्यते खलु अत्र तन्नाम सेवा नाम कीदृशी इति सेवाधर्मः नाम सः किं न तु 8 to 5 अथवा 9 to 5 स तु 24/7 इति भावः अत्र प्रकाशितः भवति कालिदासेन एवञ्च सायङ्कालः समाप्तः तथापि सन्ध्या नित्यं तत्रापि किं कालिदासः अस्मिन् अंशेऽपि तन्नाम 24/7 नाम सर्वथापि तस्याः सेवामेव कृतवान् तर्हि नित्यकर्माणि सन्ध्यावन्दनं वा यत्किञ्चित् तानि न क्रियन्ते किमिति चेत् नित्यकर्माणि तु तेन अनुष्ठितानि एवञ्च धर्मानुष्ठानम् अपि कृतं यच्च इदानीं सेवाकर्म यत् इदानीं कर्तव्यतया व्रतत्वेन यद् गृहीतम् अस्ति तदपि अनुष्ठितम् एवञ्च परस्परम् अविरोधेन कर्माणि अनुष्ठीयमानानि सन्ति दिलीपेन इति कालिदासः सुन्दरं निरूपयति तदर्थमपि किं कथं सः समयं परिकल्पितवान् तदपि सुन्दरम् यदा तावत् तत्र कश्चन समयः लब्धः इदानीं गौः गोष्ठं प्रविशति तत्र वत्सं दुग्धं पाययति गोदोहनमपि क्रियते आश्रमजनैः तर्हि तावता कालेन अनेन एतानि कर्माणि सम्पन्नानि सम्पादितानि इति सुन्दरं कालिदासः इदं करोति अस्तु अधुना अत्र इदं शब्दरूपाणि द्रक्ष्यामः गुरोः गुरुशब्दः उकारान्तः पुल्लिङ्गः षष्ठी एकवचनं सदारस्य दारैः सह वर्तते इति सदारः प्रागुक्तं दारशब्दः पुल्लिङ्गे बहुवचने एव वर्तते सर्वदा दाराः दारान् दारैः दारेभ्यः दारेभ्यः दाराणां दारेषु इति रूपाणि भवन्ति दारैः सह वर्तते इति सदारः बहुव्रीहिसमासे तावत् एकवचनमपि प्रयोक्तुं शक्यते इदानीं सदारः सदारौ सदारः इति त्रिष्वपि वचनेषु रूपाणि प्राप्यन्ते निपीड्य पीड अवगाहने इति धातुः
निपूर्वकः ल्यबन्तः त्वा प्रत्ययः तस्य ल्यवादेशः समासः अस्ति इति कृत्वा धातुपसर्गयोः समासः अस्ति इति कृत्वा त्वा प्रत्ययस्य ल्यवादेशः निपीड्य पादौ पादशब्दः पुल्लिङ्गः पादः पादौ पादाः इति रूपाणि समाप्य सम् इत्युपसर्गपूर्वकात् आप्लु व्याप्तौ इति धातोः ल्यबन्तम् अव्ययम् सान्ध्यं सन्ध्यायाः इदं सान्ध्यम् अणुप्रत्ययः तत् सान्ध्यम् अत्र द्विवचनं विधिः अत्र सन्ध्यायाः अयं सान्ध्यः विधिः इत्यस्य विशेषणं खलु विधिशब्दः पुल्लिङ्गः तस्मात् सन्ध्यायाः अयं सन्ध्यासम्बन्धी इति सान्ध्यः तं सान्ध्यं च इत्यव्ययं विधिः प्रागपि उक्तमासीत् उपसर्गे घोः किः इति सूत्रेण घुसंज्ञकात् धातोः उपसर्गे सति किप् प्रत्ययः किप् प्रत्ययान्तः शब्दः पुल्लिङ्गः वि डुधान्य धातुः खलु विधा इ अनन्तरम् आकारस्य लोपः भवति विधि इति भवति परिधिः विधिः अन्तर्धिः अवधिः एते सर्वेपि इकारान्तः पुल्लिङ्गकाः शब्दाः दिलीपः अकारान्तः पुल्लिङ्गः दोहावसाने दोहस्य अवसानं दोहावसानं तस्मिन् दोहावसाने पुनः अव्ययम् एव अव्ययं दोग्ध्रीं दोहनशीलाम् इति दत्तमस्ति पश्यन्तु दोग्धीं दोहनशीलां तत् तृन् इति प्रत्ययः तस्मात् दोहनशीला इत्यर्थः भवति तन्नाम दोग्धि तच्छीला इति दोग्ध्री तन्नाम दुह प्रपूरणे इति धातुः कामान् दोग्धि इति कथ्यते क्वचित् कामधेनुः इत्यस्य विग्रहवाक्यं तथा कथ्यते तन्नाम दोग्धि इत्यस्य प्रपूरयति इत्यर्थः अवगतं खलु तस्मात् इदानीं सः अत्र सा दोग्ध्री नाम इष्टार्थानां पूरयित्री इत्यर्थोऽपि अभिव्यक्तो भवति अतः दोग्ध्री इति शब्दः प्रयुक्तः अस्ति ईकारान्त स्त्रीलिङ्गः तृन् प्रत्ययान्तः दोग्धृ इति भवति पुल्लिङ्गे दोग्धा दोग्धारो दोग्धारः स्त्रीलिङ्गे दोग्ध्री एवं रूपाणि भवन्ति अत्र एवं भेजे भजसेवायाम् इति धातोः लिट्लकारे प्रथमपुरुषे एकवचने रूपं भेजे भेजाते भेजिरे इति रूपाणि भवन्ति भुजोच्छिन्न रिपुः भुजाभ्याम् उच्छिन्नाः भुजोच्छिन्नाः भुजोच्छिन्नाः रिपवः येन सः भुजोच्छिन्न रिपुः इति दिलीपस्य विशेषणं येन रिपवः भुजाभ्यामेव उच्छिन्नः तत्रापि सौन्दर्यं पश्यन्तु आयुधानां साहाय्यमपि नास्ति तथा बलिष्ठौ तदीयौ बाहू तथा भूताभ्यां बाहुभ्याम् अधुना नन्दिन्याः सेवा क्रियमाणा अस्ति इति सौन्दर्यम् एवञ्च निषण्णां नि इत्युपसर्गपूर्वक षदिल् विशरणगत्यवसादनेषु इति धातोः क्तप् प्रत्ययः अत्रापि प्रागुक्तं पूर्वस्मिन् पद्येपि उक्तमासीत् यत् षदिल् दकारान्तः धातुः खलु एवञ्च नि सद् क्तप् प्रत्ययः नि सद् ता इदानीं रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति तप्रत्ययस्य तकारस्यापि नकारादेशः पूर्वस्य धातोः दकारस्यापि नकारादेशः नि सन्न इति भवति अनन्तरं तत्र उपसर्गस्थ शोपदेशस्य षदिल् अस्य षत्वं भवति तत्र षत्वप्रकरणं बहु विस्तृतमस्ति किञ्चित् सूत्रं तत्र नेर्गतनतव इति किञ्चित् सूत्रमस्ति तेन षत्वं भवति नेर्गतनद इति तु नत्वविधायकं सूत्रं किञ्चित् षत्वविधायकं किञ्चित् सूत्रमस्ति तेन निषण्ण इति भवति निषन्न इति भवति इदानीम् अत्र णत्वं भवति रसाभ्यां नोणः समानपदे अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन णत्वं भवति तेन निषण्ण इति भवति रूपं तावत् आसन्न इत्यत्र पश्यन्तु आसन्न षत्वं न भवति षत्वे सति पुनः णत्वमपि भवति अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन विषण्ण इत्यादिषु पश्यन्तु षकारः भवति णत्वमपि भवति निषण्ण इत्यत्रापि आसन्न इत्यत्र न भवति अयं कश्चन भेदः
निषण्णा अत्र तावत् क्तप्रत्ययान्तशब्दः स्त्रीलिङ्गे अस्ति निषण्णः नाम उपविष्टः इत्यर्थः निषण्णाम् उपविष्टाम् आसीनाम् क्षम्यताम् अत्र मया अन्वयानुसारम् अर्थकथनावसरे निषण्णाम् इति शब्दः न निवेशितः दोहावसाने निषण्णां दोग्ध्रीम् आसीनां दोग्ध्रीम् उपविष्टां धेनुं दोहनशीलाम् एव पुनः भेजे इति अत्र सः शब्दः योजनीयः तत् पश्यन्तु एवञ्च अत्र किं दोहावसाने पुनरेव दोग्ध्रीं दो इति आगतम् भेजे भुजोच्छिन्न रिपुर्निषण्णां भेजे भुजोच्छिन्न भेजे भुज भकार जकारयोः पुनरावृत्तिः तत्रापि यदा तावत् भुजोच्छिन्न शब्दः भुजाभ्यां येन शत्रवः निर्मूलिताः तत्र किञ्चित् संयुक्ताक्षरस्य आनयनमपि सौन्दर्यः भुजाभ्याम् उच्छिन्न रिपवः शत्रवः निर्मूलिताः इति तादृश किं हननम् अथवा विदारणम् इत्यादिकानां कथने किञ्चित् संयुक्ताक्षरवत् पदं प्रयुज्यते चेत् किञ्चित् तत्र स्वारस्यमधिकं तथा प्रयुक्तमस्ति अतः एते अत्रापि किं समाप्य सान्ध्यञ्च सा इत्यागतम् निपीड्य पादौ पीपा इत्यागतम् एवञ्च एतत् सर्वमपि सौन्दर्यम् अत्र यथा स्थानं भवन्तः द्रष्टुमर्हन्ति शब्दालङ्कारविषयस्तावत् मया सर्वत्र नोच्यते तत्र तत्र कथ्यते अन्यत्र भवन्तः दृष्ट्वा स्वयमेव आस्वदितुं प्रभवन्ति एवञ्च जिज्ञासाः सन्ति चेत् कक्षायां चर्चयितुं शक्यम्